आपदुद्धारक हनुमत्स्तोत्रम्। ॐ अस्य श्री आपदुद्धारक हनुमत्स्तोत्र महामन्त्रकवचस्य विभीषण ऋषिः हनुमान देवता सर्वापदुद्धारक श्री हनुमत्प्रसादेन मम सर्वापन्निवृत्त्यर्थे सर्वकार्यानुकूल्य सिद्ध्यर्थे जपे विनियोगः। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कं दधानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवेतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मोञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कं दधानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं संवेतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मोञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह। सर्वशोकनिवारक। शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवेतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक। शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवेतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं। कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः। राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः। सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक। शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परिशृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवीतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणी श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवीतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणी श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयं। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवीतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणी श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भूहरे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारिटङ्कं ददानमच्छच्छवियज्ञसूत्रं भजे ज्वलत्कुण्डलमाञ्जनेयं। संवेतकौपीनमुदञ्चिताङ्गुलिः समुज्ज्वलन्मौञ्जितमथोपवीतिनं सकुण्डलं लम्बिशिखासमावृतं तमाञ्जनेयं शरणं प्रपद्ये। आपन्नाखिललोकार्ति हारिणे श्रीहनुमते अकस्मादागतोत्पात नाशनाय नमो नमः। सीताभियुक्त श्रीराम शोकदुःखभयावह तापत्रितय संहारिन् आञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्त कर्तव्यभ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। वज्रदेहाय कालाग्नि रुद्रायामिततेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। रामेष्टं करुणापूर्णं हनुमन्तं भयापहं शत्रुनाशकरं भीमं सर्वाभीष्टप्रदायकं कारागृहे प्रयाणे वा सङ्ग्रामे शत्रुसङ्कटे जले स्थले तथाकाशे वाहनेषु चतुष्पदे गजसिंहमहाव्याघ्र चोरभीषणकानने ये स्मरन्ति हनुमन्तं तेषां नास्ति विपत् क्वचित्। सर्ववानरमुख्यानां प्राणाभूतात्मने नमः। शरण्याय वरेण्याय वायुपुत्राय ते नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिं जयं कीर्ति प्राप्नुवन्ति न संशयः। जप्त्वा स्तोत्रमिदं मन्त्रं प्रतिवारं पठेन्नरः राजस्थाने सभास्थाने प्राप्ते वादे लभेञ्जयम्। विभीषणकृतं स्तोत्रं यः पठेत् प्रयतो नरः सर्वापद्म्यो विमुञ्चेत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकनिवारक शत्रून् संहर मां रक्ष श्रियं दापय भूहरे।